শুনুন গণেশ মন্ত্র 10 মিনিট। গণেশ মন্ত্র শ্রবণে সমস্ত বাধা দূর হয়, শত্রুনাশ ও ইচ্ছা পূরণ হয়। নমস্কার বন্ধুরা, বং স্পিরিচুয়াল চ্যানেলের পক্ষ থেকে সকলকে স্বাগত জানাই। আশা করি ঈশ্বরের আশীর্বাদে ভালো আছেন এবং সুস্থ আছেন। পুরো ভিডিও দেখতে থাকুন। যদি ভালো লেগে থাকে অবশ্যই লাইক, শেয়ার, কমেন্ট এবং সাবস্ক্রাইব করতে একদম ভুলবেন না। শুনে নেব গণেশ মন্ত্র। মনের ইচ্ছা পূরণের পথ সোজা হয় গণেশ মন্ত্র শ্রবণে। শুনে নেব গণেশ প্রণাম মন্ত্র। ওম একদন্তায় বিদ্মহে বক্রতুণ্ডায় ধীমহি তন্নো বুদ্ধি প্রচোদয়াৎ। ওম গং গণপতয়ে নমঃ। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। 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 एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्।
एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्।
एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्।
एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्।
एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्। एकदन्तं महाकायं लम्बोदरं गजाननं विघ्ननाशकरणं देवं हिरम्बं प्रणमाम्यहम्।